ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ अष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापहस्ताम् अणिमादिभिरावृतां मयूकैरहमित्येव विभावये भवानी। ॐ ऋषिरुवाच। This dhyana shloka you must be familiar. Lalita Sahasranama. Lalita Sahasranam, it is there. Okay. So we can, Gita ji. We can start, followed by Arvind ji, then Shanta ji, then Sonal ji, and finally Renuka ji. Please do. Okay. Om Ashtamodyayah Dhyanam. Om Arunam Karunatarangitakshim Dhritapasham Kushpa Pushpa Bana Chapahastam Animadhibhiravrutham Vihavritam. Mayukhairahamitveva Animabhidi Animadibhiravritam. Animadibhyavrutham Mayukhairahamitveva Vibhave Bhavani. Om Rishiruvacha. No. Om Arunam Karunatarangitakshim Dhrita Pashankusha Pushpa. Okay, Pushpa is not Pushpa there. is not Dhrita there. Pushpa is Pasha. not Okay. there. That's why I Okay. got confused. Yeah, this is generally comes by some Mm. samskara. Dhritapashankushabhanachapahastam animadibhiravrutam mayukairahamityeva vibhavaye bhavani. Aham vibhavaye. Okay, it is vibhavaye. This chant again. Okay. Dhyanam Om Arunam Karunatarangitakshim Dhritapashankusha Bana Chapahastam Animadibhir Avrutam Mayukhair Ahamitveva Vibhave Bhavani. Vibhavaye. Om That is what I was saying. Vibhavaye. Vibhavaye. Vibhavaye Bhavani. Om Rishiruvacha. ॐ अष्टमोऽध्यायः ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। अष्टमोऽध्यायः ध्यानम्।
अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूकैः अहमित्येव विभावये भवानी। ॐ ऋषिरुवाच ध्यानम् अरुणां करुणातरङ्गिताक्षीं बाणचापहस्ताम् अणिमादिभिरावृतां मयूकैः अहमित्येव विभावये भवानी। ॐ ऋषिरुवाच अथ अष्टमोऽध्यायः। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानी। ॐ ऋषिरुवाच ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच ॐ अरुणां करुणां तरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते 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 ॐ चण्डे च निहते दैत्ये मुण्डे च विनिपातिते चण्डे च निहते दैत्ये मुण्डे च विनिपातिते ॐ चण्डे च निहते दैत्ये मुण्डे च विनिपातिते ॐ चण्डे च निहते दैत्ये मुण्डे च विनिपातिते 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 बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः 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 बहुलेषु च सैन्येषु शयितेष्वसुरेश्वरः बहुलेषु च सैन्येषु शयितेष्वसुरेश्वरः बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः
चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततःकोपपराधीनचेताः शुम्भः प्रतापवान् ततःकोपपराधीनचेताः शुम्भः प्रतापवान् ततः कोपपराधीनचेताः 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 शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः उद्योगं सर्वसैन्यानां दैत्यानामादिशेषः उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः ततःकोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः
ततः कोपपराधीनचेता शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः ततः कोपपराधीनचेता शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिशेषः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिशेषः Adideshah, not Sheshah. Oh, sorry. ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः. In the first shloka, there is no Kriya Padam. So that's why we read together. Adideshaha, Adishtavan, ordered. So lit lakara. Kaha Shumbaha. Shumbaha, the word is qualified by Pratapavan and also Kopaparadhina Chetaha. Chetas is Napumsakalinga Shabda, but here it qualifies Pullinga. Therefore, it must be a compound. Bagubrigi. Kopaparadhinam Chetaha Yasya Saha. The one who has the Chetas, the mind which is overcome with Kopa, anger. Kaha Shumbaha, and mighty Shumbaha. Sarvasainnyanam Daityanam Udyogam Adideshaha. He ordered the army, all the armies, Asuras, army of Asuras to be ready. When Chande, Chanigate, Dait, Munde, Vinipatite, when Chanda and Munda were killed, Vinipatite, Boguleshu, Sainyeshu, Kshaiteshu, all Sati Saptami. Then when the entire army was destroyed, Kshaiteshu, then the Asuraha, Sureshwaraha, that is Shumbaha, another word which qualifies Shumbaha. Asuranam Ishwaraha, Sureshwaraha, he ordered the army of Asuras to get ready for the war. Then next shloka, fourth shloka. Hari Om ji, I'm just discontinuing. Sorry, I'm just. Adya sarvabalairdaitya shadashitiruda Adya sarvabalairdaitya shadashitiruda अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः अद्य सर्वबलैर्दैत्याः षडशीतिरुधायुधाः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधाः
अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः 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 कम्बूनां चतुरशीर्तिर्निर्यान्तु स्वबलैर्वृताः कम्बूनां चतुरशीर्तिर्निर्यान्तु स्वबलैर्वृताः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु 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 स्वबलैर्वृताः अद्य सर्वबलैर्दैत्याः षडशीतिरुधायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः अद्य सर्वबलैर्दैत्याः षडशीतिरुधायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः So these are the words of Shumba. So he says, Adya now, Sarva Balaihi, all Bala is army. Sarva Balaihi Daityaha, with all the armies. Shadashiti, numbers is given. Shadashiti, Shata is 6, Ashiti is 80, 86. So 86 Asuras. Udayuda, Hut Ayudaha, Ayuda weapons. So with weapons, Vritaha accompanied, so with all the 86 Asuras. And also Kambunam Chatra. Kambu is another division of Asuras. There are many divisions that are given. Kotivirya, Dhumraha, Kalakaha, Kalakeyaha. So 84 Chatura is 4. Ashiti is Chatur is 4. Ashiti 8. 80. 84. Kambunam, Daityanam, Kambu Asuras. A division, a family of Asuras. Swabalaihi Vritaha, surrounded by their own army. Let all of them Niryantu, Nirgachantu. We have to go. Let us go. Let us start. Iti Shumba says. Koti Viryani Panchashadasura. Koti Viryani Panchashadasuranam Kulani Vai.
कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै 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 कोटिवीर्याणि दसुराणां कुलानि वै कोटिवीर्याणि दसुराणां कुलानि वै कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणामिर्गच्छन्तु ममाज्ञया शतं कुलानि धूम्राणामिर्गच्छन्तु ममाज्ञया शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया शतङ्कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया शतङ्कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया शतङ्कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया शतङ्कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणामिर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाशत् असुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतङ्कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतङ्कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया ममाज्ञया निर्गच्छन्तु. By my order, let all the armies go. Who are those army? Panchashat. Panchashat is 50. 50 asuras. Asura families. Kulani, the group. They are Kotiviryas. So many Domras. Shatam 100. Kulani, Shatam Kulani. Of Domras, Nirgachantu. Let start. Mamagnaya. Let them go for the war. Then कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः
कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम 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 कालकादौर्हृदा मौर्या कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम कालकेय कालकात् Sorry जी Kalakeya, not Kalakheya. That one word, Oh okay Kalakeya. okay कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम Kalakaha, Daurhrudaha, Daurhrudaha, it's a Tadita word, Daurhruda. Anyways, it's the name of the people here. Daurhrudaha, Kalakaha, Dushtaghradayaha, maybe Daurhrud, Shrud is heart. So, but here they are referring to the Asuras and Mauryas and Kalakeyaha, all these Asuras. Yuddhaya Sajja, let them Sajja means ready. Yuddhaya Sajjaha Niryantu, Sajjaha Visarga is missing. Missing means it has become Lopa, not a typo. Amagya Tvarita, immediately let them start for the battle, get ready for the war. Next shloka. Ityajñāpya surapati shumbho bhairavashasanaha
इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः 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 इद्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः इद्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाममहासैन्यसहस्रैर्बहुभिर्वृतः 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 इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः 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 महासैन्यसहस्रैर्बहुभिर्वृतः इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाममहासैन्यसहस्रैर्बहुभिर्वृतः इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाममहासैन्यसहस्रैर्बहुभिर्वृतः इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाममहासैन्यसहस्रैर्बहुभिर्वृतः इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः सहस्रैर्बहुभिर्वृतः इति आज्ञाप्य सुरपतिः असुराणां पतिः असुरपतिः न सुरपतिः इति आज्ञाप्य असुरपतिः दट् इस् शुम्भः भैरवशासनः Bhairava is not Bhairava. Bhairava is terrible. The one who has Shasanah, one who is Shasaka, the ruler, who is a terrible ruler. Then Bhagubhihi Mahasainyaihi, surrounded by Bahu, many armies, he started Nirjagama, went. Ayantam Chandika Drishtva Tatsainyamati आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणम्
आयान्तं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यं मदिभीषणम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यं मदिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् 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 आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् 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 ज्यास्वनैः पूरयामास धरणी गगनान्तरम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यं मतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यं मतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् चण्डिका आयान्तं तत्सैन्यमतिभीषणम् तत्सैन्यं दृष्ट्वा Chandika Devi, having seen the army, which is a terrible Atibhishanam army, then what did she do? Purayamasa, he filled the entire space with Jyasvanehi. Jyasvana is the sound of the bowstring. Jyasvanehi Purayamasa Puritavati. She filled the entire space with the sound of Jyasvanehi Purayamasa Gaganantaram Dharani Gaganantaram. Gagana is a space between the Dharani and Gagana. Antaram is space. Gagana is sky. Dharani is Prithvi. Fill the entire space between the earth and the sky with the sound. Jyasvanehi Purayamasa Chandika. Then Tatasimho Mahanadamativa Kritavan Nripa. Tatasimho Mahanadamativa Kritavan Nripa. ततः सिंहो महानादमतीव कृतवान् नृप
ततः सिंहो महानादमतीव कृतवान् नृप ततः सिंहो महानादमतीव कृतवान् नृप ततः सिंहो महानादमतीव कृतवान् नृप ततः सिंहो महानादमतीव मतीव घृतवान् नृप ततः सिंहो महानादमतीव कृतवान् नृप ततः सिंहो महानादमतीव कृतवान् नृप ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् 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 घण्टास्वनेन तन्नादम् अम्बिका शोप बृंहयत् घण्टास्वने तन्नादम् अम्बिका शोपबृंहयत् घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् ततः सिंहो महानादमतीव कृतवान् नृप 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 घण्टास्वनेन तन्नादम् अम्बिका शोपबृंहयत् ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादम् अम्बिका शोपबृंहयत् ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् ततः सिंहः महानादं कृतवान्. Simple, it's a sentence. Then the lion made a heavy roar, roared loudly. Then Gantasvanena, by the bell, by the sound of the bell, Ambika Tannadam, Ambika Cha Upabrahmayat, and Ambika Upabrahmayat intensified, Upabrahm Brihidatu, Nijantarupa, Brahmayat intensified the sound of her bell by ringing the bells. Gantasvanena. Then 10th shloka, with that we will stop. Sharanji, Dhanar. sorry, which bells, Sharanji? The bell what she has, she's wearing. Gantanada. Oh, She's also called Chandra Ghanta. Another name is that. One of the names of Devi. Okay. Dhanurjya Simha Ghantanam Nada Purita Dingmukha. Dhanurjya Simha Ghantanam Nada Purita Dingmukha. धनुर्ज्या सिंहघण्टानां नादा पूरितदिङ्मुखा
धनुर्ज्या सिंहघण्टानां नादा पूरितदिङ्मुखा धनुर्ज्या सिंहघण्टानां नादा पूरितदिङ्मुखा धनुर्ज्या सिंहघण्टानां नादा पूरितदिङ्मुखा धनुर्ज्या सिंहघण्टानां नादापूरिततिङ्मुखा धनुर्ज्या सिंहघण्टानां नादापूरिततिङ्मुखा धनुर्ज्या सिंहघण्टानां नादापूरितदिङ्मुखा धनुर्ज्या सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः खाली जिह्वे विस्तारितानना निनादैर्भीषणैः खाली जिह्वे विस्तारितानना निनादैर्भीषणैः खाली जिज्ञे विस्तारितान्नना निनादैर्भीषणैः काली जिज्ञे विस्तारितान्नना निनादैर्भीषणैः काली जिज्ञे विस्तारितानना निनादैर्भीषणैः काली जिज्ञे विस्तारितानना निनादैर्भीषणैः काली जिज्ञे विस्तारितानना निनादैर्भीषणैः काली जिज्ञे विस्तारितानना निनादैर्भीषणैः काली जिह्वे विस्तारितानना निनादैर्भीषणैः काली जिह्वे विस्तारितानना धनुर्ज्या सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः खाली जिह्वे विस्तारितानना धनुर्ज्या सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितान्नना धनुर्ज्या सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितान्नना धनुर्ज्या सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना धनुर्ज्या सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना धनुर्ज्या सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना धनुर्ज्या सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना धनुर्ज्या सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिह्वे विस्तारितानना धनुर्ज्या सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिह्वे विस्तारितानना What is tanana? Vistarita anana. Anana it is. Ananam is mukam. Okay. Kali jigye, that is the main sentence. Kali jigye. Jitavati, the remote, litlakar, remote past. Jigye. Kali, that is Devi. Jigye, Jitavati. By making sound. By making sound, she overwhelmed. That is the sound of Dhanurjya. Already we saw Jya Swanehi. Jya means string. Dhanu is bow. So by making sound with the bowstring. And the Simhaganta Anam and sound of the roarings of the lion. And Nana the Purita Dingmukha, all the directions were filled up
by this nada, the sound, and also Bhishanaihi, Ninadaihi, Bhishanaihi, meaning by the terrible sounds. So in addition to the sound which comes from Vistarita Anana, from our mouth which is wide open, Vistarita. Anana means face, also mouth. So the sound which came from her mouth, by that she overwhelmed. Jigye. Okay, we'll stop here. This chapter is Rakta Bija Vada. There's more than 50 shlokas, I think. Take some time. We'll see. We'll stop here. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om. Dhanyavadaha. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಶರಣಜಿ. ಥ್ಯಾಂಕ್ ಯು. Why are not ಧನ್ಯವಾದ coming? ಶರಣ್ಜಿ. Ji, Shantaji. Over Huh? program la over உங்களுக்கு. ಓ